रोहनाय नमः। क्व आसीत एषु दिवसेषु? पित्रे न्याय नमः। अहं विद्यालये प्रोजेक्टेषु व्यस्तः आसम्। स्वीकरोत इमम्। ओ, तव पितुः अत्यधिकोपकारम्। द्रव्यं विना असहायः आसम्। त्वरिदेत विद्युत शुल्कं देयं भवति। भवन्तः डिजिटल फाइनेंशियल सर्विसेस तथा च डिजिटल पेमेंट सहायेन सौलभ्येन विधेयकानां पूर्तिं कर्तुं शक्नुवन्ति। अस्य प्रयोगः अत्यंत उपयोगी वर्तते। सुरक्षित एवं प्रयोगे सुलभता अपि अस्ति। अहमपि श्रुतवान् सन्दर्भे अस्मिन्। कृपया सविस्तरं वद। श्रवणान्तरं तु रोचकं प्रतीयते। ओम रोहन, डिजिटल पेमेंट, ई पेमेंट, डिजिटल च उपकरणः यथा मोबाइल फोन, कंप्यूटर्स च माध्यमेन एकेन धनरक्षण कोशेन अन्यत्र कोशे रूप्यकाणां स्थानान्तरणस्य माध्यमः वर्तते। एतत् माध्यमं कैश पेमेंट अपेक्षा अति उत्तमं पेमेंट इतस्य उपायः वर्तते, यतोहि एतत् अत्यधिक सुविधा युक्त प्रकारं वर्तते। अस्मिन् प्रकारे मानवान् रूप्यकाणां आवश्यकता अल्प भविष्यति। अस्मिन् प्रयोगे मोबाइल फोन, आधार नंबर अथवा वित्तपत्रकस्य आवश्यकता भवति। वयं यूपीआई एप्स, यूएसएसडी या ई वॉलेट्स यथा माध्यमेन सर्वदा स्वयं प्रारंभ भुगतान प्रक्रिया माध्यमेन कुत्रापि तथा च कदापि भुगतानं सौलभ्येन कर्तुं शक्नुमः। सर्वकारेण डिजिटल पेमेंट इति प्रक्रियां प्रोत्साहनार्थं भुगतान प्रक्रियायां अत्यधिका मात्रायां रोचकः प्रस्तावः सन्ति। उदाहरणेन 2000 रूप्यकाणां सेवाकरस्य भुगतानं डिजिटल मोड प्रक्रियायां अतिरिक्त लाभ भवति। तथा च इंधने 0.75% लाभ भवति। तथा च सर्वकारी बीमा उद्योग माध्यमेन बीमा प्रीमियम में 10% लाभ भवति। डिजिटल भुगतानस्य विविध प्रकारः भूत्वा अपि अवगमनस्य विवरणस्य अभिलेखानां स्वचलित माध्यमेन रक्षणं भवति। डिजिटल भुगतान विषये लो रिस्क नो रिस्क अस्ति। मोबाइल वॉलेट्स मध्ये अपि लो रिस्क भवति यदि मोबाइल अनलॉक अथवा उद्घाट्य पासवर्ड स्मरणं न भवति। कार्ड स्पिन अभावे कार्यं न करोति, तथापि यदि करोति चेत् किञ्चित् समये कार्ड ब्लॉक भविष्यति। AEPS अस्मिन् मध्ये अस्माकं अंगुलियानां चिह्नस्य आवश्यकता भवति। अनेन प्रकारेण कोशे अत्यधिक धनस्य आवश्यकतां भवति। इदानीं वयं डिजिटल भुगतानस्य महत्वपूर्ण प्रकाराणां चर्चा कुर्मः। ये सन्ति कार्ड्स, POS, USSD, ई वॉलेट च AEPS। इदानीं प्रत्येकानां प्रकाराणां ज्ञानं प्राप्तं कुर्मः। कार्डस्य त्रिविध्यं यै वित्तीयसंस्थायै प्रसारः क्रियते, प्रीपेड कार्ड, डेबिट कार्ड, क्रेडिट कार्ड च। प्रीपेड कार्डस्य प्रयोगः सीमित राशि समुपयोगाय भवति, यथा मोबाइल रिचार्जः। एतानि सर्वाणि व्यवस्थाः ग्राहकस्य कोषालये प्रीलोड भवति। डेबिट कार्ड बैंक खाता सम्बन्धः भवति। एतानि सर्वाणि धनकोषालयेन द्वारा करंट सेविंग ओवरड्राफ्ट प्रकाराणां धारकाणां कृते भवन्ति। अयं कार्डः बैंक अकाउंट स्थितयः सीमा वर्तते, तदाधारेण कैश विड्रॉल, वस्तु क्रयः, ऑनलाइन क्रयः कार्येषु आगच्छति। अस्य उपयोग एक व्यक्तितः उपरं डोमेस्टिक अर्थात घरेलू धन स्थानान्तरणार्थं भवितुम् अर्हति। भारतीय रिजर्व बैंकः इति माध्यमेन अनुमोदित धनकोषालयः तथा च अपरः संस्था द्वारा क्रेडिट कार्ड इत्यस्य प्रयोगः भवति। अधिकांश क्रेडिट कार्ड्स इत्यस्य पार्श्वे पूर्व अर्जित राशिः अग्रिम विकल्पः भवति। येन ये इत्यस्य धारणं कुर्वन्ति तेषां कृते रूप्यकाणां निष्कासनस्य अनुमतिं ददाति। अस्मिन् प्रयोगावसरे केचन बिन्दवः अथवा न रूपिणः भवन्ति। इदम् अल्पकालस्य ऋणस्य कृते शॉर्ट टर्म लोन अत्यधिक व्ययुक्त प्रकारः वर्तते, यतोहि क्रेडिट कार्ड धारकाणां कृते उच्च ब्याज दरस्य राशेः प्रावधानं भवति। वर्तमाने पूर्व अर्जित राशेः यानि कैश एडवांसेस कृते 24% अतिरिक्त राशेः व्यय भवति। निष्कासित राशेः 3% तः 5% राशेः शुल्क रूपेण आहरणं भवति। अधिकांश रूपेण केनापि प्रकारस्य सुविधा न भवति।
अवधिरूपी यदा नकद राशि आहरणं भवति तदैव तस्योपरि अतिरिक्त शुल्कस्य व्यय भवति। पूर्व राशिः सर्वदा निर्धारित राशि पर्यन्तं भवति। तस्य नाम कैश क्रेडिट लिमिट इति। रुपे कार्ड क्रेडिट डेबिट कार्डस्य भारतीयं प्रास्पम् अस्ति। एतत् अन्तर्राष्ट्रिय कार्डवत् यय वीजा अथवा मास्टर कार्डवत् भवति। मम पार्श्वे अयं क्रेडिट कार्डः वर्तते, परमस्योपयोगं न जानामि। एटीएम तः धन निसारणाय भवन्तः। निश डेबिट क्रेडिट कार्डः एटीएम मशीन मध्ये दयम भवति। पुनः चतुरांतमकः निजी पिन ददातु। धन निसरणापेक्षा तेन अकाउंट स्थित धन ज्ञानमपि कुर्तुं शक्नोति। किम् अहम् अस्योपयोगः रिटेल शापोपरि अपि कर्तुं प्रभवामि? ओम सत्यम् प्रोसेस एवमस्ति। डेबिट कार्ड स्टोर कैरियराय ददातु। व्यापारी POS मशीन द्वारा कार्डम सक्रियं करोति। तया नय राशिं लिखति। ततः ग्राहकः पिन दर्जं करोति। क्रय राशिः उपभोक्तुः खातातः हीनः भवति। व्यापारी मुद्रित शुल्क प्रपत्रोपरि उपभोक्तुः हस्ताक्षरं स्वीकृतय स्वमीपे स्थापयति प्रपत्रम् अपि चापरं प्रति प्रददाति उपभोक्तारम्। अन्ते च एतदाधारेण सरलतया अहं विद्युत जल दूरभाष शुल्क प्रदाने समर्थो अस्मि। आम अवश्यम्। वायुयात्र अथवा रेल टिकट संरक्षणे अपि एतत् प्रयुज्यते। रेस्टोरेंट मध्ये देय राशि प्रयोगायम् आपणेषु अथवा ऑनलाइन क्रय एटीएम तः रूप्यकाणि निष्कासने एवच बहुषु स्थलेषु प्रयोगः दृश्यते। किं भवान् POS मशीन सन्दर्भे विस्तारपूर्वकं विवरणं दास्यन्ति? पॉइंट ऑफ सेल मशीन अथवा POS एवं विद्युतम उपकरणं वर्तते। यद्यपि रिटेल लोकेशनों परि कार्ड भुक्तानाय प्रयोगः कर्तुं शक्यते। POS इतस्य कार्यं उपभोक्तुः क्रेडिट डेबिट कार्ड ज्ञान स्वीकरणम्। उपभोक्तुः बैंक खाता मध्ये पर्याप्त राशि वर्तते न वा एतद्विषयम्। उपभोक्तुः खातातः विक्रेतुः खातायां धनांतरणं संपादनम्। आय व्यय विवरण ज्ञानम् अपि च रसीद मुद्रणम्। मोबाइल आधारित रूपेण POS बनाम MPOS एकम फ्री पॉइंट ऑफ सेल क्लाउड इत्याधारित समाधानम् वर्तते, यस्मिन् स्मार्टफोन टैबलेट इत्यनयोः प्रयोगः उद्योग प्रबंध क्षेत्रे तथा च ग्राहकानां निर्माणं कृते भवति। डीमोनेटाइजेशन ड्राइव इत्यनेन ये विक्रेता गणः सन्ति ते अपि नकद राशेः व्यापारस्य अपेक्षा MPOS इत्यस्य प्रयोगं प्रारभ्यते, यत् पूर्णरूपेण प्रबन्धस्य प्रदानं करोति। MPOS क्रमेण उपभोक्तानां कृते तथा च व्यापारी वर्गाणां कृते व्यक्तिगत पारस्परिकं च लाभस्य आदान प्रदानं दुर्वन्ति। MPOS इति माध्यमेन आपणिकः कुत्रापि उपभोक्ता द्वारा पेमेंट नेतुं शक्नुवन्ति। ग्राहक जनः क्रेडिट कार्ड डेबिट कार्ड डिजिटल वॉलेट माध्यमेन POS मोबाइल इत्यस्योपरि सौलभ्येन पेमेंट कर्तुं शक्नुवन्ति। उभयो व्यापारी ग्राहकश्च लॉयल्टी प्रोग्राम इत्यस्य लाभः भवति, यत् सतत रूपेण पेमेंट ट्रांजैक्शन एकीकृत भवति। यदा वयं डिजिटल कार्डोपयोगं कुर्मः तदा कतिपयावधान प्रयोगः सम्पाद्यः? ओम, यद्यपि भवान् कार्डस्य उपयोगं करोति तदा किं कर्तव्यं न कर्तव्यं सन्दर्भे अस्मिन् शृणु। निज डेबिट क्रेडिट कार्ड प्राप्तिकाले सुनिश्चयकरणं स्यात् यत् स्वागत वेलकम किट पूर्णतया बन्धः वर्तते न वा। कार्डस्य पश्चात् हस्ताक्षरं करोतु। निज कार्डस्य स्थापनं सावधानपूर्वकं स्यात् यथा धनस्य। यदि भवतां कार्डः विस्मृतः केनापि अपहृतः तदा सद्यः संसूच्यम्। सर्वदा वदेयं यत् कार्ड भवतां दृष्टिसमक्षे स्वाइप भवेत्। एतत् वद्यं यत् भवतां दूरभाष संख्या
अद्यतनीय स्यात् अपि च क्रय विक्रय सूचना दाने समर्थ्य स्यात् पंजीकृत भवेत्। यदि भवताम् आवासीय संकेतः दूरभाषः वा परिवर्तितः तर्हि एतत् संसूच्यं सद्यः। कश्चित् अनरिकॉग्नाइज्ड ट्रांजैक्शन संदर्भे सद्यः कस्टमर केयरोपरि सम्पर्कः कर्तव्यः। वीजा द्वारा एनेबल सुरक्षा विषय वेरीफाई हेतु स्वयं ऑनलाइन ट्रांजैक्शन पासवर्ड हेतुते रजिस्ट्रम करोतु। ट्रांजैक्शन पासवर्ड इत्यस्य जनरेट समये किम करणीयम किम न करणीयम इत्यस्य विषये ज्ञानं भवति। पासवर्ड मध्ये न्यूनतम 8 अंका भवन्ति तथा अधिकतम रूपेण 16 अंका भवन्ति। पासवर्ड साफल्य निर्माणाय संख्यात्मक अंकानां तथा वर्णानां संयोजनं भवेत्। उदाहरणार्थम् अस्मिन् मध्ये न्यूनातिन्यूनः 3 संख्यात्मक अंकः भवेयुः तथा 3 कैपिटल वर्णाः भवेयुः, अन्यथा 2 संख्यात्मक अंकः एवं 1 कैपिटल वर्णाः भवेत्। पासवर्ड पूर्व पासवर्ड अथवा ऑनलाइन बैंकिंग चैनल इत्यस्य लॉगिन आईडी सदृश न भवेत् तथा च पूर्व सतत 6 परिवर्तनशील पासवर्ड सदृश न भवेत्। पासवर्ड मध्ये विशिष्ट वर्णः या स्पेशल कैरेक्टर स्पेस च न भवेत्। अस्मिन् रिपीटिंग कैरेक्टर इत्यस्य आवृत्ति वार इयम् एव भवेत् तथा सक्सेसिव कैरेक्टर्स वारत्रयमेव भवेत्। सुरक्षा दृष्टो सामान्यतः प्रयुक्त शब्दः यथा कंप्यूटर इंटरनेट आदि पासवर्ड रूपे प्रयोगस्य अनुमतिः न भवति। रिन्यूवलात् प्राक् अथवा कार्ड कैंसिल संदर्भे कार्डं चतुर्भागेषु कर्तेनं कृत्वा समयकूतया नष्टं करोतु। यदि भवान् निज कार्डं हाई रिस्क केन्द्री मध्ये प्रयोगं कपेत् तदा कस्टमर केयरतः वार्तां कृत्वा परिवर्तयतु। यदा कार्ड विस्मृतं भवति अथवा चोर्णं भवति तथा च पिन इत्यस्य ज्ञानं अपरव्यक्ते समग्यं भवेत् तर्हि बैंक इत्यस्य प्रतिनिधिन सूचनां ददातु। निज कार्डं मा ददातु कमपि भवतु सः बैंकस्य प्रतिनिधिः वा प्रमुखः। कमपि कार्ड संख्यां समाप्ति तिथिं CVV संख्यां मा प्रददातु। निज कार्डस्य प्रयोगः गेमिंग पोर्नोग्राफी लॉटरी द्यूत असुरक्षित भुगतान साइटो परी माम करोतु। एटीएम पिन कार्डो परी मा लिखतु। कस्यमपि क्रेडिट कार्डस्य छाया प्रति न देयः भवतु किमपि कारणम्। रिक्तावेदन प्रपत्रेषु हस्ताक्षरम मा करोतु, यही बैंक एजेंट द्वारा प्रपूर्यते। निज इंटरनेट बैंकिंग खातां कमपि पब्लिक कंप्यूटरों परि उद्घाटयतु। निज क्रेडिट कार्ड असुरक्षित वेबसाइटों परि उपयोगम मा कुरु। किमपि ऑनलाइन ट्रांजैक्शन पूर्वे सर्वदा अद्यो एड्रेस बार इत्यस्य स्थापनं कृत्वा यत् HTTPS इत्यनेन सह प्रारंभम भवति तथा च तत्र क्लोज्ड गोल्डन पैडलॉक भवति। किमपि असुरक्षित वेबसाइट मध्ये स्वगुप्त अकुस्य उपयोगः न भवेत् यस्मिन् लॉक सिंबल न भवेत्। इदं चिह्नः दर्शयति यत् वेबसाइट भवतां संवेदनशील डेटा इत्यस्य संचरणे अथवा ट्रांसमिशन समये एकं एन्क्रिप्शन टेक्नोलॉजी इत्यस्य उपयोगः कर्तुं शक्नोति। कश्चिदपि ईमेल SMS जाल माध्यम आगच्छत् यद्यपि भवतां क्रेडिट विवरणं पृच्छति। कश्चिदपि ईमेलस्य उत्तरं मा प्रददातु यद्यपि व्यक्तिगत विवरणं कार्ड नंबरं पृच्छति अपि च तदर्थ विविध योजनाः प्रतिपादयति। अद्युना भवान् कार्ड विषये विशिष्टं भवाम स्वीकृतवान् चततु अस्य गतिविधि मध्यमे भागं ग्रहिष्यामः। USSD इत्यस्य तात्पर्यं अनस्ट्रक्चर्ड सप्लीमेंटरी सर्विस डाटा। एतत् प्रत्युपभोक्तु कृते नेशनल यूनिफाइड USSD प्लेटफॉर्म द्वारा प्रदत्त एवं लघु कोडम 499# अनीन सह बैंकिंग सेवायाः उपयोगाय अनुमतिं दहाति। एतदुपयोगः 5000 रुपयकानां
प्रयोगाय क्रियते। *99# NPCI इत्येकं USSD इत्याधारित मोबाइल बैंकिंग सेवा वर्तते। इयं सेवा अन्य दूरसंचार सेवा प्रदातृन समूहे साकं उपस्थितं करोति। पंजीकृत मोबाइल नंबर इत्यनेन *99# इत्यप्रयोगं कृत्वा कोऽपि सर्वे वित्तीय सेवानां प्रयोगं कर्तुं शक्नोति। इयं सेवा सर्वे GSM प्रदातृणां तथा मोबाइल इत्यस्मिन् कार्यं करोति। एतादयाम केशाम पदार्थानाम आवश्यकत्वं भवति। एतदर्थः बैंक अकाउंट कश्चित् अपि दूरभाषः यद्यपि GSM नेटवर्कोपरि भवेत् एकं रजिस्टर्ड मोबाइल नंबरः भवेत्। मम पार्श्वे सर्वाणि वस्तूनि सन्ति, परम इयं सेवा कयं प्रारम्भ्य? प्रथमं निज बैंकं गच्छतु, ततः निज दूरभाष संख्या खातया सह संयोजय। भवतां कृते UPI पिन UPIN च प्राप्तं भविष्यति यत् सर्वदा स्मरणं भवेत्। एतत् अतीव सरलम्। अहं सद्यः एव अस्याः सेवायाः प्रारम्भ करिष्यामि। स्मरन्तु NUUP अस्याः सेवायाः उपचरि उपरि शुल्कस्य प्रावधानम् अपि भविष्यति, परन्तु ट्रायानेन प्रति ट्रांजेक्शन इतस्य राशि ₹1.50 निर्धारिता अस्ति, तथा किमपि एग्जैक्ट चार्ज पुष्टे संबंधित दूरसंचार सेवा ऑपरेटर संपर्कं कर्तुं शक्नोति। किं भवान् USSD अस्य लाभं वदिष्यति? ओम् अवश्यमेव। USSD साधारणं प्रयोगे सौविध्यकरम्। एतत् SMS तः अपि सुरक्षितः वर्तते। एतत् प्रत्येक GSM हैंडसेट उपरि कार्यं करोति। एतदर्थः GPRS कनेक्शन आवश्यकत्वं न भवति। उत्तमं। परमहं अन्य सेवया रूप्यकाणि कयम् अन्तर्तव्यानि? एषा साधारण प्रक्रिया वर्तते। निज दूरभाष संख्या खातता योजयतु। भवन्तः स्वपञ्जीकृत मोबाइल द्वारा *99# इति डायल कुर्वन्तु। तर्हि ओके इत्यनेन विकल्पेन सह वेलकम विंडो इतस्य उद्घाटनं भवति। तर्हि ओके इतस्योपरि क्लिक कुर्वन्तु। भवतां पार्श्वे विभिन्नां भाषाणाम् उपस्थित भविष्यते, तत्र क्लिक कृत्वा निरूपयतु। भवतां समीक्षे विभिन्नानां भाषाणां विंडो उद्घाटित भवति। आवश्यक विवरणस्य पूर्ति कुर्वन्तु, तथा च स्वपार्श्वे विकल्पानां समीपे स्थित संबंधित अंकान् प्रेषितं कृत्वा बैंकिंग इतस्य चयनं करणीयं भविष्यति। अनन्तरं स्व रेफरल कोड इत्यस्यं पुष्टिं कृत्वा एक इत्यस्य प्रयोगं कृत्वा विंडो इत्यस्य त्याग कर्तुं शक्नुवन्ति, तथा च सेंड इत्यस्य विकल्पस्य उपरि क्लिक कर्तुं शक्नुवन्ति। इदानीं भवतः स्वेच्छानुसारेण रूप्यकाणां स्थानान्तरणं कर्तुं शक्नुवन्ति। अनन्तरं स्व IFSC पुष्टिं कृत्वा नेक्स्ट विंडो मध्ये स्वकोशालय संख्या क्रमाहु इतस्य पुष्टिं कुर्वन्तु। अनन्तरं राशि पुष्टिं कुर्वन्तु यस्यः राशिः भवन्तः स्थानान्तरणं कर्तुं इच्छन्ति। अन्ते ट्रांजेक्शन इत्यस्य पूर्णार्थं स्व UPI पिन इत्यस्य प्रविष्टिं कुर्वन्तु। एतावत् पर्यन्तं USSD सन्दर्भे अधिगतः चलन्तु। एतत् सन्दर्भीय क्लापेषु भागं गृह्णन्तु। AEPS इतस्य तात्पर्य आधार अनेबल्ड पेमेंट सिस्टम। इयं सेवा बैंक ग्राहकं आधार प्रयोगाधारेण संबंधित आधारतः उद्घाटित बैंक खाता अपि च तदाधारित आय व्यय अधिकारं प्रददाति। बैंकिंग कॉरेस्पोंडेंट BC VLE इतस्य संबंधेन POS माइक्रो ATM इतस्योपरि बैंकः आय व्यय संदर्भेनुमतिं ददाति। उपभोक्ता निज खाता बैंक मध्ये आधार संख्या अथवा BC VLE सहायेन प्रारभ्यते। उपभोक्तायेन केनापि एप्स केन्द्रोपरि पिनम विना अथवा पासवर्डम विना विशिष्टव्यं कुर्तुम हर्ति। एतत् सेवा प्रारम्भाय के आवश्य विषयाः सन्ति? तत्र पदार्थत्रस्य आवश्यकतम् एव। भवता केन बैंकेन सह सम्बन्ध? IIN आधार संख्या रजिस्ट्रेशन समये
अंगली छापः स्वीक्रियते। कृपया माम संबोधय यद्यपि विभिन्न सेवाः AEPS द्वारा प्रदीयते। AEPS मुख्यतः बैंकिंग ट्रांजैक्शन हेतुवे प्रयुज्यते। अवशिष्ट राशि ज्ञानम्, राशि निष्काशनम्, राशि संचयकरणम्, आधारात् आधारे फंडांतरणे, समुचित मूल्ययुक्तापणेषु क्रयकरणे। UPI इत्यस्य तात्पर्यो अयम् यूनाइटेड पेमेंट इंटरफेस इति। एतत् प्रणाली उपभोक्तुः स्मार्टफोन तः त्वरित इलेक्ट्रॉनिक भुगतानाय वर्तते। इमीडिएट पेमेंट सर्विस इत्यस्य एडवांस वर्जनम् वर्तते। UPI 24 होरां यावत् फंडांतरणम् अनुमति प्रददाति। एतत् दूरभाष प्रयोगाधारेण उपभोक्तुः स्वरूपं प्रमाणीकरोति। एतत् सदा 360 दिवसेषु 24 होरासु कार्यं करोति। अहमस्याः सेवायाः उपयोगं कथं करिष्यामि? अस्याः सेवायाः लाभार्थं भवन्तं वस्तुद्वयम् आवश्यकता अस्ति। एकं दूरभाषयन्त्रं यत्र UPI एप् भवेत्, अपि च बैंक खाता इति। कृपया संबाधाय यत् कयं कार्यं करोति। निःशङ्काय एतत्तु मात्रं चरणं त्रस्य प्रोसीजरः वर्तते। प्रथम चरणं बैंकं UPI डाउनलोड करोतु, ततः नाम दूरभाष संख्यायां प्रदाय विद्युत ID निर्माणं करोतु, ततः खाता विवरणं प्रदाय रजिस्ट्रं करोतु। स्मर्तव्यं यत् इयं प्रक्रिया एकस्मिन् काले एव भवति। पुनः द्वितीय चरणे क्रयकृत पदार्थानां चार्ट मध्ये योजयतु। पुनः पेमेंट विकल्पोपरि गच्छतु, ततः पेमेंट थ्रू UPI इत्यस्य चयनं करोतु। व्यापारिभ्यः निज विद्युत ID प्रददातु। तृतीय चरणेषु क्रयकृत पदार्थ अस्ति कृति हतेव भवतां दूरभाषस्य विंडो एप मोबाइल मध्ये UPI एप मध्ये आगच्छति। सुरक्षा पिन दानांतरम सफलतम प्रक्रिया प्रतिपुष्टि भवताम दूरभाषे अगच्छति। परम किम अस्याः सेवायाः समुपयोगे बैंक डिटेलोद्घाटनस्य आवश्यकता वर्तते? नहीं, उपभोक्तुः नाम, बैंक खाता नंबरः, IFSC, शाखा विवरणादिमस्य प्रक्रिया UPI द्वारा समाप्ता जाना। इतत्र डेबिट कार्ड प्रभृति भौतिकोपकरणानापि समाप्तम् अकरोत्। नेट बैंकिंग प्रभृति बहुविकल्पीय प्रक्रिया वशिष्टं स्यापि न आवश्यकत्वम्। एतत् सरलतम एप्लीकेशन वर्तते, यस्य उपयोगं कश्चन अपि कर्तुं शक्नोति। एतत् झरीति सुरक्षितं, प्रमाणिकत्वं च प्रददाति। एतत् कुत्रापि प्राप्यते। एतत् कैशलेस डिजिटल सामंजस्य मार्गमुह घाट्यति। चलानवत द्रव्यानुसेत प्रेषणाय अस्य प्रयोगः संपाद्यते। उपभोक्ता उपयोगिता शुल्कं, विद्यालय शुल्कादिम ऑनलाइन दानाय अपि UPI इत्यस्य कर्तुं शक्यते। अस्य सेवायै कीदृशः एपः डाउनलोड करणीयः? भवान भारतस्य राष्ट्रीय भुगतान निगमम NPCI द्वारा विकसितः भीम एप डाउनलोड कर्तुं शक्यते। मोबाइल फोन माध्यमेन शीघ्रतमा सुरक्षितः रिलायबल नगद भुगतान एनेबल हेतुवे प्रथमतः भीमः प्रारम्भो भवत्। भीम UPI आवेदनमपि च बैंक खाततः अन्तः प्रचलित खाता इंटर ऑपरेबल वर्तते। किं भवान भीम एप संदर्भे डिटेलतः प्रयुज्यते? आम अवश्यमेव। भीम एप इत्यस्य विशेषतासु सम्मिलितमस्ति। बैलेंस ट्रांजैक्शन च इत्यनयो विवरणस्य जांच भवति। द्वितीय QR कोड्स इत्यस्य प्रयोगावसरे रूप्यकाणां गमनम आगमनम च। तृतीय 10,000 रूप्यकाणां तः 20,000 पर्यन्तं भुगतानस्य ट्रांजैक्शन 24 होरे यच्चे अनुमति स्वीकृति। चतुर्थः पेमेंट एड्रेस इति माध्यमेन रूप्यकाणां प्रेषणं तथा च रूप्यकाणां अनुरोधं, मोबाइल नंबर इत्यस्योपरि रूप्यकाणां प्रेषण अनुरोधं च। पंच मोबाइल नंबर MMID माध्यमेन रूप्यकाणां प्रेषणं, IFSC कोड कोष संख्या माध्यमेन धनस्य प्रेषणं।
षष्ठः भुगतान स्कैन च विकल्पयोः उपयोगं कृत्वा धनस्य प्रेषणम्। सप्त आधारे नंबर धनस्य प्रेषणम्। अष्ट कस्मिन्नपि कोषालये फंड स्थानान्तरार्थम्। नवम यः धनस्य प्राप्तिं करोति तस्य पूर्वे नामांकनम् तथा लाभार्थे कोषालय संख्याया आवश्यकता नास्ति। दशम रूप्यकाणां स्थानान्तरं कुत्रापि कदापि च। भीम ऐप इत्यस्य किञ्चित् सीमा भवति। एकस्मिन् समये एकस्य अकाउंट प्रविष्टि भवितुम् अर्हति। वर्चुअल पेमेंट एड्रेस अथवा आभासी भुगतान इत्यस्य अनुमति भवति। अनियमित रूपेण पूर्वे वीपीए भवतां मोबाइल नंबर सह संलग्नमस्ति। वयमस्य एपस्य उपयोगं कयं कर्तुं शक्नोमः। भीम ऐप इत्यस्य आरंभ समये भवतां केचन नियमानां आवश्यकता भविष्यति। आदौ गूगल प्ले स्टोर मध्ये गच्छन्तु तथा च भीम ऐप अन्वेषणं कुर्वन्तु। ऐप सूच्यां भीम ऐप इत्यस्य चयनं कृत्वा इंस्टॉल कुर्वन्तु। इंस्टॉलेशन अनन्तरं भीम इत्यस्य आरम्भार्थं ओपन अस्योपरि क्लिक कुर्वन्तु। अनन्तरं स्वभाषायाः चयनं कृत्वा नेक्स्ट कुञ्जी उपरि क्लिक कुर्वन्तु। पुनः अग्रिम अर्थात सब्सिक्वेंट विंडो इत्यस्य नेक्स्ट टैब मध्ये क्लिक कुर्वन्तु। लेट्स गेट स्टार्टेड कुञ्जोपरि क्लिक कुर्वन्तु। नेक्स्ट कुञ्जीं प्रेषणं कृत्वा स्वमोबाइल नंबर इत्यस्य सत्यापितं कुर्वन्तु। अनन्तरं स्वपासकोड इत्यस्य चयनं कृत्वा अस्य पुष्टिं कुर्वन्तु। अनन्तरं सूच्यां स्वकोशालस्य चयनं कृत्वा अग्रे गमनार्थं नेक्स्ट उपरि क्लिक कुर्वन्तु। वयं भीम एप्सोपयोगः द्रव्यप्रेषणे कथं कुर्याम? स्ववीपीए अथवा कोशालय विवरणस्य उपयोगं कृत्वा धनस्य स्थानान्तरणं क्लिक कुर्वन्तु। लाभार्थे वीपीए स्थापितं कृत्वा अनन्तरं अकाउंट प्लस आईएफएससी विकल्पस्योपरि क्लिक कुर्वन्तु। अनन्तरं लाभार्थी कोशालय विवरणं स्थापितं कृत्वा किं भीमस्य उपयोगं कृत्वा धनस्य प्राप्तिः क्रियते? ओम अमश्यमेव। धनार्थं संग्रह रिक्वेस्ट कुञ्जी उपरि क्लिक कुर्वन्तु। अनन्तरे व्यक्तेः मोबाइल नंबर अथवा वीपीए स्थापितं कृत्वा येन भवतः धनमिच्छन्ति राशिं स्थापितं कृत्वा रिक्वेस्ट इत्यस्य उपरि क्लिक कुर्वन्तु। अनन्तरं पेयर अथवा भुगतान कर्तम स्व स्मार्टफोन मध्ये पेमेंट इत्यस्य एक्सेप्ट अथवा रिजेक्ट करनार्थम नोटिफिकेशन प्राप्तम भवति। भुगतानकर्ता भुगतानार्थं क्यूआर कोड इत्यस्य उपयोगमपि कर्तुं शक्नोति। स्वपिन स्थापितार्थं केचन सरल सोपानाः सन्ति। आदौ बैंक अकाउंट विकल्पस्योपरि क्लिक कुर्वन्तु। अनन्तरं सेट यूपीआई पिन विकल्पस्योपरि क्लिक कुर्वन्तु। अन्ते स्वकोशालय संख्याया विवरणं स्थापितं कृत्वा सबमिट कुर्वन्तु। यथा वयं यूपीआई विषये ज्ञातवन्तः आगच्छतु क्रियाकलापे अस्मिन् भागं गृहीष्यामः। ई वॉलेट इत्यस्य तात्पर्यः इलेक्ट्रॉनिक वॉलेट इति। एतत् हि एक प्रकारकः इलेक्ट्रॉनिक कार्ड भवति। यद्यपि संगणकं स्मार्टफोन माध्यमेन ऑनलाइन ट्रांजैक्शन हेत्वे प्रयुज्यति। ई वॉलेट भवतां निजी खातातः युक्तः भवेत् येन भुगतानं भवेत्। अस्योपयोगः क्रेडिट डेबिट कार्ड वत् भवति। ई वॉलेट इत्यस्योपयोग पक्षे तर्कः वर्तते यत् कार्गत रहित आयस्य व्ययस्य प्रयोगः भवेत्। आगच्छतु ई वॉलेट इत्यस्य सन्दर्भे विस्तारपूर्वकं जानीमः। ई वॉलेट एक प्रकारकः प्रीपेड खाता वर्तते येन उपभोक्ता भविष्य विषयक ऑनलाइन ट्रांजैक्शन हेत्वे धन संग्रहीकरणं करोति। इयं खाता पासवर्डेन सुरक्षिता भवति। उपभोक्ता गृह सामग्री हेत्वे ऑनलाइन ट्रांजैक्शन इत्यादयो भुगतान हेत्वे अस्य प्रयोगः कर्तुं शक्यते। ई वॉलेट मध्ये द्वौ मुख्यौ घटकौ वर्तते सॉफ्टवेयर इन्फॉर्मेशन। सॉफ्टवेयरः निजी विवरणं संरक्षितं करोति अपि च संग्रहित तथ्यं समपि सुरक्षिती करोति। अन्य पक्षे इन्फॉर्मेशन घटकः उपभोक्तुः विवरणस्य संग्रहः वर्तते।
अत्र तस्य नाम, संकेत, पेमेंट मेथड, भुगतान राशि, डेबिट क्रेडिट डिटेल इत्यादयः सम्मिलिताः भवन्ति। एतद् रोचकम्, परं अहमस्य कथं प्रयोक्तुं शक्नोमि? एतत् सरलतमः, भवन्तः निज फोन मध्ये ऐप डाउनलोड करोतु। पुनः समस्त आवश्यक विवरणं प्रदाय, साइन अप करोतु, ततः एकं पासवर्ड मिलति। पुनः डेबिट क्रेडिट ई बैंकिंग इस्तेमाल कृत्वा निज ई वॉलेट मध्ये धनं ददातु। ऑनलाइन क्रय विक्रयनान्तरं ई वॉलेट स्वयमेव भुगतान फॉर्मोपरि उपभोक्तु विवरणं समुपस्थापयति। डिजिटल भुगतानान्तरं विवरणं डाटाबेस मध्ये स्वयमेव संरक्षितं भवति। मम पितम एकः व्यापारी वर्तते, भुगतानं प्राप्यते, ई वॉलेटस्य कयं प्रयोगं कुर्मः? व्यापारी कृते अपि चरणं त्रयं पूर्ववद्वे वर्तते, यथा सामान्य जनानां कृत भवति। ततः व्यापारी पद मुक्त्वा स्वीकृत राशिं प्राप्नोतु। उत्कृष्टम्, एतत् अति सरलम्। किं मां वदिष्यन्ति यत् ई वॉलेट प्रयोगाय केषाम् आवश्यकत्वम्? आम् सत्यम्, तत्र चतुर्णां पदार्थानामावश्यकत्वं भविष्यति। एकं बैंक अकाउंट, एकं स्मार्टफोन, 2G, 3G, 4G कनेक्शन, एकं निःशुल्कं ई वॉलेट एप्स च। SBI बडी एकं ई वॉलेट अस्ति, यस्य प्रयोगः केचन सरल सोपानां पालनं कृत्वा डाउनलोड कर्तुं शक्नोति। आदौ गूगल प्ले स्टोर मध्ये गच्छतु तथा स्टेट बैंक बडी एप इत्यस्य अन्वेषणं करोतु। ऐप इतस्य संघानार्थम इंस्टॉल टैब इतस्योपरि प्रेषणं कृत्वा। इंस्टॉलेशन अनन्तरं ऐप उद्घाट्य स्वभाषायाः चयनं कुर्वन्तु। अनन्तरं साइन अप कृत्वा स्वविवरणस्य प्रविष्टि कुर्वन्तु। अनन्तरं स्वपंजीकृत मोबाइल नंबर इतस्योपरि प्राप्त ओटीपी प्रविष्टं कुर्वन्तु। अनन्तरं चतुर अंकानां डिजिट प्रविष्टं कृत्वा पुष्टिं कुर्वन्तु। अन्ते ऐप इत्यस्य नियमानां स्वीकारार्थं एक्सेप्ट कुञ्जीम् आरम्भं कृत्वा प्रविष्ट कुर्वन्तु। स्वपिन इत्यस्य प्रविष्टं कृत्वा लॉगिन कुर्वन्तु। स्व वॉलेट मध्ये धनस्य संग्रहार्थं ऐड मनी इत्यस्य उपरि क्लिक कुर्वन्तु। अनन्तरं राशि प्रविष्टं कुर्वन्तु, यस्य राशि वॉलेट मध्ये संग्रह इच्छन्ति। भुगतान इत्यस्य मोड चयनं कृत्वा कंटिन्यू इत्यस्य उपरि क्लिक कुर्वन्तु। अनन्तरं स्व डेबिट कार्ड इतस्य विवरणस्य प्रविष्टि कृत्वा भुगतान कर्तुं शक्नोति। जनरेट ओटीपी विकल्पस्योपरि क्लिक कुर्वन्तु। पंजीकृत मोबाइल नंबर इतस्योपरि प्राप्त ओटीपी प्रविष्ट कृत्वा सबमिट कुर्वन्तु। एवमेवः द्रव्य प्रेषणायः सेंट मनी इत्यत्रः क्लिक करोतु। अनन्तरं लाभार्थी कॉन्टैक्ट नंबर प्रविष्टं कृत्वा कंटिन्यू इतस्योपरि क्लिक कुर्वन्तु। राशे प्रविष्टं कुर्वन्तु, यस्य प्रेषणं कर्तुम् इच्छति। अनन्तरं कंटिन्यू कुर्वन्तु। अन्ते पिन इतस्य प्रविष्टं कृत्वा तथा धनस्य स्थानान्तरणे कन्फर्म इतस्योपरि क्लिक कुर्वन्तु। ई वॉलेट इत्यस्य उपयोगकाले केचन विचारणीयः बिन्दवः सन्ति, यथा मोबाइल इत्यस्य सुरक्षार्थं पासवर्ड पैटर्न च अन्योपयोगं कुर्वन्तु। केनापि सह स्व ई वॉलेट प्रमाणपत्रस्य सहभागिता न कुर्वन्तु। स्वकीय ई वॉलेट मध्ये अत्यधिक धनस्य संचय न कुर्वन्तु। अनेके मर्चेंडाइजिंग, साइबर सिक्योरिटी, डिजिटल सर्विसेज यथा कार्ड्स, मनी ट्रांसफर, ई बैंकिंग इत्यादीनां प्रयोगावसरे भवतां व्यक्तिगत सूचना अथवा डेटा इतस्य सुरक्षार्थं साइबर सुरक्षायाः प्रावधानं वर्तते। साइबर सुरक्षा कंप्यूटर, नेटवर्क, प्रोग्राम, डेटा च एतासाम् अनाधिकृत उपयोगे अथवा अटैक संबंधित सुरक्षायाः प्रविधि अस्ति, यस्यः उद्देश्यं शोषणम् अस्ति। आईसीटी उपयोगे साइबर सुरक्षा आत्मविश्वास तथा च सुरक्षायाः निर्माणं करोति, यतो हि सूचना समाज द्वारा विश्वासस्य निश्चितता भवेत्। अस्य उद्देश्यः दुर्घटना दुर्बलता च इत्यनयो अल्पीकरणम् अस्ति।
तथा च घटनानां प्रतिक्रिया रिकवरी डेटा एश्योरेंस लॉ एनफोर्समेंट सैन्य गुप्त कार्याणां च सुरक्षार्थं नीतिसु स्थानस्य उपादेयता अस्ति। साइबर सुरक्षा अधिकांशतः संसारे सर्वान् नागरिकान् व्यवहारिक रूपेण स्पर्शति। इयं मानव विकासेन सह सूचना समाजे अर्थात् इन्फॉर्मेशन सोसाइटी सर्वोच्च एकीकरणे व्यापक अवसरान् प्रदानं करोति। अयं ज्ञानस्य व्यापक समीपस्य तथा च नीतिनां रणनीतिनां च विकासाय समर्थनं करोति। साइबर सुरक्षायाः किं करणीयं किं न करणीयं कस्यापि प्रतिक्रिया समये सावधानी भवेत्। सुनिश्चितं भवेत् यत् यदा भवन्त कस्यापि वायरलेस कनेक्शन्स इत्यनेन सह कनेक्ट भवन्तु तर्हि भवन्तः सभ्यक नेटवर्क मध्ये संयोजनं कुर्वन्ति अन्यथा SSID स्वरूपे ज्ञानं भवति। इत्थं न स्वीकरोतु यत्र नामः ट्रस्टेड सोर्स तः अगच्छति। एतादृशः पासवर्ड इत्यस्य उपयोगः न करणीयं यत् अपर केस लोअर केस लेटर्स च विशेषवर्णः भवेत्। परिचित नाम अथवा संस्थानाम उपयोग न करणीयं यथा भवतां परिवारस्य सदस्यः जन्मदिवस इत्यादि। डुअल अथवा मल्टी फैक्टर प्रमाणीकरणस्य लाभः अवश्यमेव ग्रहणीयम्। उदाहरणार्थम् अनेकः वेबसाइट इदानीम् एकं यूजर नेम तथा पासवर्ड व्यक्तिवा सौलभ्यं प्रदानं कुर्वन्ति यथा स्मार्ट कार्ड पिन उपयोगकर्तायाः चयनित सुरक्षित छायाचित्रं यत् लॉगिन मध्ये स्मरणं भवति। यदा अन्य विकल्पं भवति तर्हि यूजर नेम पासवर्ड अन्यो प्रयोगः न कर्तव्यमिति। पासवर्ड इतस्य एका सूची सुरक्षित भवेत् तथा च तासां सूच्यां मास्त्रयं पर्यन्तं परिवर्तनं भवेत्। एकमेव पासवर्ड दीर्घकाले प्रयोगं न कर्तव्यम्। स्वकॉर्पोरेट पासवर्ड स्वव्यक्तिगत पासवर्ड तः भिन्नं स्थापयतु। स्वव्यक्तिगत पासवर्ड इत्यर्थं स्वकंपनीय इतस्य पासवर्ड इतस्य प्रयोगं न करणीयम् अथवा अस्य विपरीतमपि। सुनिश्चितं कर्तव्यं यत् भवतां संगणकं लेटेस्ट पैटर्न वायरस सिग्नेचर्स च परिपूर्णं भवेत्। न मन्ये यत् वायरस इति अन्वेषण सॉफ्टवेयर सर्वदा कार्यं कर्तुं शक्नोति। नॉन कॉन्फिडेंशियल डेटा अपलोड इत्यर्थं सामान्यीकरणे क्लाउड डेटा सिस्टम इत्यस्य उपयोगः कर्तव्यम्। भवन्तः अनुपस्थित स्थितो स्वसंगणकस्य उपयोगार्थं मित्राणां पारिवारिक सदस्यानां सहयोगिनां च उपरि विश्वासं न कुर्वन्तु। स्वडेटा इत्यस्य बैकअप रिमूवेबल मीडिया मध्ये स्थानान्तरणं कृत्वा सुरक्षित स्थाने स्थापयतु। एतदन चिन्तनीयं यत् भवतां डेटा इत्यस्य मेंटेन सुरक्षितं च रक्षार्थं दायित्वं कस्यापि अनस्य वर्तते। स्व ईमेल्स अवधानेन सह पश्यतु तत् सुनिश्चितं भवेत् यत् सोर्स हेडर कस्यापि वैलिड एड्रेस इत्यतः भवितव्यम्। स्वसंगणके मालवेयर इत्यस्य संधारणार्थं मैलिशियस वेबसाइट इत्यस्योपरि लिंक प्रेषणं कृत्वा स्वरक्षां कुर्वन्तु। दशम प्रतिष्ठित साइबर सुरक्षा संस्थानतः संबंध स्थापित करणीयम्। स्वसंस्थां अंतरजिले सुरक्षायार्थं नीतिनां तथा च प्रक्रियानां उपरि अधो चर्चा भवेत्। दुर्घटनायाः प्रतीक्षा न